प्रणम्य संविन्मार्गस्थानागमज्ञान् महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः यस्य श्रीपादरजसा रञ्जते मस्तके शिवः रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चन्निष्प्रपञ्चा गुरो स्मृतिः तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनम्। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात् पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत् नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान् महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः यस्य श्रीपादरजसा रञ्जते मस्तके शिवः रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चन्निष्प्रपञ्चा गुरो स्मृतिः तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनम्। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात् पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत् नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान् महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः यस्य श्रीपादरजसा रञ्जते मस्तके शिवः रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः। गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः। योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते। शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चन्निष्प्रपञ्चा गुरोः स्मृतिः। तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनं। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात्। पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत्। नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः। साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः। त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान्महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः। प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः। यस्य श्रीपादरजसा रञ्जते मस्तके शिवः। रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः। समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः। गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः। योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते। शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चन्निष्प्रपञ्चा गुरोः स्मृतिः। तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनं। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात्। पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत्। नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः। साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः। त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान्महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः। प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः। यस्य श्रीपादरजसा रञ्जते मस्तके शिवः। रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः। समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः। गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः। योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते। शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चन्निष्प्रपञ्चा गुरोः स्मृतिः। तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनं। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात्। पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत्। नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः। साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः। त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान्महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः। प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः। यस्य श्रीपादरजसा रञ्जते मस्तके शिवः। रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः। समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः। गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः। योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते। शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चं निष्प्रपञ्चा गुरो स्मृतिः। तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनम्। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात्। पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत्। नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः। साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः। त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्। प्रणम्य संविन्मार्गस्थानागमज्ञान्महागुरून्। प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः। प्रमाददोषजमलप्रविलापनकारणम्। प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुका स्मृतिः। यस्य श्रीपादरजसा रञ्जते मस्तके शिवः। रमते सह पार्वत्या तस्य श्रीपादुका स्मृतिः। यस्मै सर्वस्वमात्मानमप्येकवृत्तिभक्तितः। समर्पयति सच्छिष्यस्तस्य श्रीपादुका स्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः। गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुका स्मृतिः। आधारे परमाशक्तिर्नाभिचक्रे हृदाज्ञयोः। योगिनीनां चतुष्षष्टिस्तस्य श्रीपादुका स्मृतिः। शुक्लरक्तपदद्वन्द्वं मस्तके यस्य राजते। शाम्भवन्तु तयोर्मध्ये तस्य श्रीपादुका स्मृतिः। अन्यत्सर्वं सप्रपञ्चं निष्प्रपञ्चा गुरो स्मृतिः। तस्माच्छ्रीपादुकाध्यानं सर्वपापनिकृन्तनम्। पालनाद्दुरितच्छेदात् कामितार्थप्रपूरणात्। पादुकामन्त्रशब्दार्थं विमृशन्मूर्ध्नि पूजयेत्। श्रीगुरोः पादुकास्तोत्रं प्रातरुत्थाय यः पठेत्। नश्यन्ति सर्वपापानि वह्निना तूलराशिवत्। काशीक्षेत्रं निवासस्तव चरणजलं जाह्नवी श्रीगुरो नः। साक्षाद्विश्वेश्वरो नस्तव वचनतया तारकब्रह्मबोधे। त्वच्छ्रीपादाङ्किता भूरिह भवति गयास्त्वत्प्रसङ्गः प्रयागः। त्वत्तोऽन्यत्तीर्थदेवः क्वचिदपि च वयं न प्रतीमः पृथिव्याम्।